श्रूयते वा? श्रूयते भगिनी, आरम्भं कुर्मः। श्रूयते भगिनि। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरं, वन्दे संस्कृतमातरम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी, वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। वन्दे वृन्दावनचरं वल्लभी जनवल्लभं, जयन्ती सम्भवं धाम वैजयन्ती विभूषणम्। नमः सर्वेभ्यः। अद्यतन श्लोकः 58तमः श्लोकः। स्तुतिः एव अनुवर्तते देवानाम्। अत्र अपरम् एकं दृष्टान्तमिव दर्शयति कविवरः। धनदातारः भवन्ति किल, ये ऋणं स्वीकृत्य धनं यच्छन्ति, ऋणार्थं यच्छन्ति धनं। तदा केन बलेन ते धनं यच्छन्ति? मूलम् अपि गतं चेत् किं कुर्वन्ति इति, किं कुर्मः इति भीतिः स्यात्। ते प्रतिभूः इति एक विश्वासपत्रं भवति, बाण्ड् वा श्यूरिटी वा भवति, अथवा कदाचित् किमपि पत्रं, गृहस्य पत्रं वा अथवा स्वर्णं वा किमपि प्रतिभूरूपेण दत्वा यः धनग्रहीता अस्ति, यः धनं स्वीकरोति, सः मूलधनं प्राप्नोति। अनन्तरं यदा प्रत्यर्पयति तदा तत्र वृद्धिसहितं सः प्रत्यर्पयति। एवं यः धनिकः, धनदाता अस्ति, तस्य आजीविका एषा। सः एतेन तस्य जीविका भवति। सः ऋणेन उपजीवति। ऋणं यद् प्राप्स्यति जनेभ्यः, तस्मात् सः उपजीवति। कदा प्रयच्छति, कथं प्रयच्छति इत्यादिकं तु तद् प्रतिभूः एव तत्र विश्वासवस्तु, श्यूरिटी इति अस्ति। तथैव जनाः कर्माणि आचरन्ति। वयं वदामः किल, इदानीं वयं यत् फलम् अनुभवामः सर्वमपि अस्मिन् जन्मनि कृतं न, पूर्वकृतं कर्म एव। प्रायः बहु घोरं पापकर्म चेत् अथवा अत्यन्तम् उत्कृष्टपुण्यकर्म चेत् तस्मिन्नेव जन्मनि फलं भवति। नो चेत् पूर्वकृतं एव, पूर्वकृतस्य एव वयम् इदानीं फलम् अनुभवामः। उदाहरणार्थं कश्चित् स्वार्थं त्यक्त्वा निस्वार्थतया 10 वर्षाणि, 20 वर्षाणि, 30 वर्षाणि परोपकाराय एव जीवति। बहून् वृक्षान् सः उक्तवान्, वृक्षाणां पालनं करोति, जनानां संरक्षणं करोति, प्राणरक्षणं करोति। एवं पुण्यकर्म तस्य तस्मिन्नेव जन्मनि फलं भवति। नो चेत् घोरं पापकर्म आततायिनः यद् कुर्वन्ति तस्यापि तस्मिन् जन्मनि एव फलं भवति। अन्यथा वयं तु जन्मान्तरे एव न, कल्पान्तरेषु अपि कर्मफलम् अनुवर्तते। कथं तद् कल्पान्तरे अपि भवति इति चेत्, परमात्मनः सृष्टौ सर्वमपि सम्यक् एतादृशकर्मफलरक्षणं भवति। अमुकाय अमुकस्य कर्मफलं सम्यक् दीयते एव।
तद् कथं कर्माणि अनुतिष्ठन्ति इत्युक्ते भक्ताः अपि अस्तु परमात्मा यत्किमपि लघु पुण्यकर्म अहम् इदानीं करोमि कल्पान्तरेषु अपि एतस्य विनाशः न भवति कर्मणः फलं भवति एव इति कृत्वा कर्माणि अनुतिष्ठन्ति भक्ताः तद् धर्माय वा भवतु मोक्षाय वा भवतु इति अत्र आशयः वयं श्लोकं पठामः त्रिवर्गमपवर्गं वा त्रिवर्गमपवर्गं वा प्रतिलब्धुं प्रयस्यताम् प्रतिलब्धुं प्रयस्यताम् प्रलयेष्वपि दीर्घायुः प्रलयेष्वपि दीर्घायुः प्रतिभूस्त्वदनुग्रहः प्रतिभूस्त्व अनुग्रहः त्रिवर्गमपवर्गं वा प्रतिलब्धुं प्रयस्यताम् प्रलयेष्वपि दीर्घायुः प्रतिभूस्त्वदनुग्रहः पदच्छेदं कुर्मः त्रिवर्गम् अपवर्गं वा प्रतिलब्धुं प्रयस्यतां प्रलयेषु अपि दीर्घायुः प्रतिभूः त्वदनुग्रहः अत्र क्रियापदं नास्ति अध्याहारेण वयं क्रियापदं भवति इति स्वीकुर्मः अन्वयं कर्तुं परिणमते इति तात्पर्यं किन्तु भवति इति अर्थे एव क्रियापदं कः भवति त्वदनुग्रहः तव अनुग्रहः भवति केषां प्रयस्यतां प्रयत्नं कुर्वतां किं कर्तुं प्रयस्यतां प्रतिलब्धुं कं प्रतिलब्धुं त्रिवर्गम् अपवर्गं वा त्वदनुग्रहः कथं भूतः प्रतिभूः इव भवति तत् कीदृशं तद् इत्युक्ते कथं भूतः इत्युक्ते प्रतिभूः सापि प्रतिभूः कीदृशः प्रतिभूः दीर्घायुः प्रतिभूः लांग स्टैंडिंग श्यूरिटी इति अर्थः कदा प्रतिभूः भवति प्रलयेषु अपि सः अनुग्रहः प्रलयेषु अपि भवति दीर्घायुः भवति इदानीम् अन्वयः त्रिवर्गम् अपवर्गं वा प्रतिलब्धुं प्रयस्यतां त्वदनुग्रहः प्रलयेषु अपि दीर्घायुः प्रतिभूः तव अनुग्रहः एव प्रतिभूः तव अनुग्रहः एव अत्र श्यूरिटी अस्ति आम् मया यद् इदानीं कश्चन धनं ददाति किल धनिकः यदा प्राप्नोमि वा न वा इत्यस्य विश्वासं कथं कः करोति इत्युक्ते प्रतिभूः एव विश्वासस्य वस्तु तथा अत्र भगवतः अनुग्रहः एव अनुग्रहं विश्वस्य एषः जीवः कर्माणि अनुतिष्ठति इति अर्थः इदानीं वयं प्रतिपदार्थं पश्यामः ततः परं तात्पर्यं पश्यामः प्रथमपदमस्ति अन्वयक्रमे त्रिवर्गं वर्गत्रयं पुरुषार्थे धर्मः अर्थः कामः त्रिवर्गः उच्यते त्रिवर्गम् उच्यते धर्मार्थकामान् त्रयाणां वर्गाणां समाहारः त्रिवर्गम् इति धर्मार्थकामान् अपवर्गं वा अपवर्गः इत्युक्ते मोक्षः निर्वाणम् अवसानं प्रतिलब्धुं प्रयस्यतां प्राप्तुं प्रयतमानानां यथा प्रयतते इति क्रिया अस्ति तथैव प्रयस्यति इति अपि क्रिया भवति चतुर्थगणे भवति
तस्य शत्रन्तं रूपं प्रयस्यताम्। यदि प्रयतते इति भवति चेत् शानच् प्रयतमानः इति। तादृशं प्रयतमानानां त्वदनुग्रहः एव तव प्रसादः प्रलयेषु अपि प्रलयसमयेषु अपि कल्पान्तरेषु अपि। कदाचित् जनाः वदन्ति किल, केचन वदन्ति कल्पान्ते कर्माणि विनश्यन्ति वा इति संशयं पृच्छन्ति। न विनश्यति, कल्पान्ते अपि। यदा देवतानाम् अपि अन्तं भवति। अमराः इति वदामः देवान्, किन्तु अस्माकं मनुष्याणाम् अपेक्षया तेषाम् आयुः अत्यन्तं दीर्घं, किन्तु शाश्वताः ते अपि न। किन्तु अमराः इति तेषाम् अत्यन्त दीर्घायुः विगणय्य वयं तान् अमरान् वदामः। तथा देवतानाम् अपि परिवर्तनं भवति किल। तर्हि देवताः प्रार्थयते, भक्तः सूर्यभगवन्तं प्रार्थयते, अग्निभगवन्तं प्रार्थयते, अथवा चन्द्रभगवन्तं प्रार्थयते, कुबेरं प्रार्थयते, वरुणदेवं प्रार्थयते। एवं चेत् तेषां कल्पान्ते अन्यकल्पे कदाचित् सः एव अग्निस्थाने न भवेत् किल। पदवी भवति तत्सर्वम्, अग्निः, वायुः, कुबेरः इति। पदव्याम् अपरः आगच्छति चेत् सः विस्मरति वा कर्मफलं दातुम्? एवं चेत् न भवति। परमात्मा शाश्वतः परमात्मा स्थिरं सर्वस्य अपि गणनां स्मृत्वा तत्तत् देवतायाः द्वारा कर्मफलदानं करोति इति एव अत्र भावः। प्रतिलब्धुं प्रयस्यतां त्वदनुग्रहः तव प्रसादः प्रलयेषु अपि कल्पान्तरेषु अपि दीर्घायुः प्रतिभूः। प्रतिभूः इति पदस्य विशेषणपदं दीर्घायुः, अतः एव अत्र पुल्लिङ्ग शब्दः चिरस्थायी। एतद् बहुव्रीहि समासः, पुल्लिङ्गपदं दीर्घायुः प्रतिभूः। प्रतिभूः इत्युक्ते लग्नकः। धनिकस्य यः धनदाता भवति, ऋणाय एव ददाति, सः फ्री न ददाति, किन्तु यः धनं प्रयच्छति सः धनिकः। यः स्वीकरोति डेक्टर किल, सः अधर्मऋणः, अधमर्णः। अधमर्णः इत्युक्ते डेट् यः स्वीकरोति सः। अनयोः मध्ये यः तिष्ठति विश्वासार्थं तस्य एव नाम प्रतिभूः। किं तिष्ठति? कदाचित् एक बॉण्ड् पेपर् भवति, अथवा किमपि एक गृहस्य पत्रं भवति, अथवा सुवर्णम् अडगु वेक्करदु इति वदामः, अथवा अन्यत् किमपि, अथवा कोऽपि ग्यारेण्टर् भवति। अन्यः एकः ग्यारेण्टर् आगत्य हस्ताक्षरं करोति। एवं तयोर्मध्ये किमपि एकं वस्तु तिष्ठति किल, विश्वासार्थं। तस्य वस्तुनः नाम एव प्रतिभूः। तर्हि कीदृशः सः प्रतिभूः? चिरस्थायी। भगवतः प्रसादः एव प्रतिभूः इति भवति इति वदति अत्र। तात्पर्यं पश्यामः। यथा वृद्ध्याजीवाः इत्युक्ते वृद्धिः भवति, इंट्रेस्ट, तया तेषां जीविका चलति। तादृशजनाः वृद्ध्याजीवाः, वृद्ध्या येषाम् आजीविका भवति, ते प्रतिभुवं विश्वस्य वृद्ध्यर्थं धनं प्रयुञ्जते। प्रतिभुवं यद् डेट् अस्ति, बाण्ड् अस्ति, श्यूरिटी अस्ति, तद् विश्वस्य वृद्ध्यर्थं धनं यच्छन्ति, इन्वेस्ट् कुर्वन्ति, अथवा एतद् ऋणरूपेण यच्छन्ति, वृद्ध्यर्थं धनं प्रयुञ्जते। तथा सन्तः सज्जनाः त्वत्प्रसादमेव कल्पान्तरेषु अपि फलप्रदं विश्वस्य
त्रिवर्ग अपवर्गार्थानि कर्माणि त्रिवर्ग कर्मणां फलानि प्रयच्छति अपवर्गस्य अपि फलं यथा भवति तादृशकर्माणि अनुतिष्ठन्ति तादृशकर्माणि ते कुर्वन्ति। अत्र एकवाक्यं वदति व्याख्याता अज्ञादि तत्तत् कर्मदेवतानां कल्पान्तरेषु असंभवात् इति भावः। अग्निः एव हविर्वाहनः इति वदामः। अग्निदेवता हविस् गृह्णाति तत्तत् देवतायै गत्वा अर्पयति। तर्हि तेषां देवतानां द्वारा भगवान् परमात्मा कर्मफलानाम् आदानं प्रदानं वितरणं च करोति इति। कर्मणाम् आदानं कर्मफलस्य प्रदानं च करोति इति। इदानीं वयं पदविवरणं पश्यामः। त्रिवर्गम् इति प्रथमपदं। त्रयाणां वर्गाणां समाहारः त्रिवर्गम् इति द्विगुः अत्र। अपवर्गम् अपवृज्यते संसारः मुच्यते अनेन इति अपवर्गः तम् अपवर्गम्। प्रतिलब्धुं प्रति उपसर्गपूर्वक लब् धातोः तुमुन्नान्त प्रत्ययः प्रतिलब्धुं। प्रयस्यताम् यस् प्रयत्ने प्रयस्यति यस् इति धातुः प्रयत्ने इति अर्थः। प्रयस्यति चतुर्थगणीयाः एवं भवन्ति किल अस्यति इति तादृशम्। य इति तत्र विकरणप्रत्ययः भवति। दीव्यति दिवादिगणः अत्र प्रयस्यति। शत्रन्तं पदम् एतत्। शत्रन्तं पदं कथं भवति? प्रयस्यत् इति प्रातिपदिकं प्रयस्यन् प्रयस्यन्तौ प्रयस्यन्तः इति भवति। तस्य षष्ठी बहुवचनं प्रयस्यताम्। त्वदनुग्रहः तव अनुग्रहः त्वदनुग्रहः षष्ठी तत्पुरुषसमासः। दीर्घायुः दीर्घायुः इति पदम् आयुष शब्दः नपुंसकलिङ्ग शब्दः एव वयं जानीमः। आयुः आयुषी आयुंषि। किन्तु अत्र दीर्घायुः इति नपुंसकलिङ्गे न भवति पुल्लिङ्गे भवति। कारणम् अत्र एतद् दीर्घायुः इति पदं प्रतिभूः इति पदस्य विशेषणं। प्रतिभूः इति पुल्लिङ्गशब्दः अतः दीर्घायुः अपि समस्तपदं पुल्लिङ्गे भवति। दीर्घम् आयुः यस्य सः दीर्घायुः प्रतिभूः। प्रतिभूः प्रतिरूपः प्रतिनिधिव। प्रतिरूपः येन केनापि रूपेण मध्ये यद् वस्तु अस्ति तद् प्रतिरूपः उच्यते। विश्वासस्य एक सिम्बालिक् थिङ्ग्। द्वयोर्मध्ये विश्वासः भवेत् किल, दाता स्वीकर्ता द्वयोर्मध्ये। तर्हि विश्वासस्य रक्षणार्थं यद् वस्तु भवति तस्य नाम प्रतिभूः। एकवारं वयं श्लोकं पठामः। त्रिवर्गमपवर्गं वा प्रतिलब्धुं प्रयस्यताम् प्रलयेष्वपि दीर्घायुः प्रतिभूस्त्वदनुग्रहः। वयम् उपमा अलङ्कार विषये दृष्टवन्तः। किञ्चित् विस्तरेण अत्र यादवाभ्युदय महाकाव्यस्य प्रथम सर्गे एतावत् पर्यन्तं पठितानां श्लोकानां मध्ये कुत्र कुत्र उपमा आसीत् इति वयं किञ्चित् दृष्टवन्तः। अद्य वयम् अपरम् एकम् अलङ्कारं पश्यामः। वस्तुतः अद्यतन यः श्लोकः अस्ति तत्र परिणाम अलङ्कारः अस्ति, किन्तु ततः पूर्वं
रूपक अलङ्कारम् अनवगत्य एतस्य अवगमनं किञ्चित् क्लेशाय भवेत्। अतः एव वयं रूपकम् आदौ पश्यामः। भगिनी तत्र नोट्स् मध्ये एव अन्ते आसीत्, दर्शयति वा? एकनिमिषं पश्यामि। अत्र नास्ति भगिनि, एकनिमिषं पश्यामि। अद्यतन एतद् मध्ये अस्तु, अद्य यद् प्रेषितवती तत्र अन्ते नास्ति वा? अस्ति भगिनि। दृश्यते वा? अत्र रूपकालङ्कारस्य विषये वयं पश्यामः। अत्रापि अप्पय्यदीक्षितः महाभागः एव अस्यापि व्याख्याता वस्तुतः। करोति इति पर्याप्तिः काव्यम् इति अलङ्कारः। तत्र काव्यसौन्दर्यवर्धक अंशाः एते अलङ्कारादयः। तत्र वयम् उपमा बहु प्रसिद्ध अलङ्कारः शब्दालङ्काराः भवन्ति, अर्थालङ्काराः भवन्ति। अनुप्रास यमकादयः शब्दालङ्काराः, उपमारूपकादयः अर्थालङ्काराः। तत्र अर्थालङ्कारेषु द्वितीयः अलङ्कारः रूपकः, रूपकालङ्कारः। रूपकस्य लक्षणं किम् इति पश्यामः। विषय्यभेदताद्रूप्यरञ्जनं विषयस्य यत् रूपकं तत् त्रिधाधिक्य न्यूनत्व अनुभयोक्तिभिः। अत्र अस्माभिः प्रथमवाक्ये किञ्चित् अवधानं देयं भवति। विषयी विषयः इति पदद्वयम् अस्ति। विषयी कः? विषयः अस्य अस्ति इति विषयी उपमानभूतं पद्मादि विषयी इति उच्यते। विषयः प्रकृतविषयः, यस्य विषये वयम् इदानीं चर्चां कुर्मः काव्ये। मुखं, कदाचित् मुखं विषयः भवति, कदाचित् कृष्णः, तर्हि उपमेयं यदस्ति तदेव विषयः। उपमेयभूतं मुखादि, विषयी उपमानभूतं पद्मादि इति। रूपके किं भवति? विषयिणः विषयिणः रूपेण विषयस्य अभेदताद्रूप्याभ्यां रञ्जनम् इत्युक्ते आरोपणं भवति। यत्र विषये इत्युक्ते उपमेये विषयिणः उपमानस्य ताद्रूप्यम् अभेदत्वं वर्णितं भवेत्, तत्र रूपकालङ्कारः भवति। उदाहरणम्, एकम् उदाहरणम् अत्र अस्ति। अयं हि, हे नास्ति, अयं हि धूर्जटिः साक्षात् येन दग्धा पुरःक्षणात्। पुरतः राजा अस्ति, सः कविः वदति एषः राजा एव धूर्जटिः। धूर्जटिः कः? शिवः। शिवः येन पुरः दग्धाः,
पुरः इत्युक्ते नगराणि, पुः पुरौ पुरः, पुरः दग्धाः, शत्रुनगराणि दग्धानि। त्रिपुर संहारविषये अत्र उक्तम्, क्षणात् दग्धानि। तर्हि वस्तुतः एषः कविः कस्य प्रशंसां करोति? राज्ञः प्रशंसां करोति। तर्हि अयं हि धूर्झटिः। उपमा मध्ये किं भवेत्? अयं धूर्झटिः इव इति भवति। तत्र सादृश्यमपि उच्यते। सामान्यधर्मः भवति। कस्मिन् विषये सामान्य अत्र? पराक्रमे। अयं राजा धूर्झटिः इव पराक्रमशाली, येन नगराणि दग्धानि इति भवति। अत्र इव नास्ति, एव इति अस्ति। तर्हि रूपकम् अयं हि धूर्झटिः, अयमेव साक्षात् धूर्झटिः, अयमेव शिवः इति तत्र रूपकं भवति। उपमेय उपमानयोः अभेदः। किन्तु रूपके एतत् स्मर्तव्यं यत् उपमेयस्य उपमानस्य च स्पष्टभेदः भवति। कदाचित् पुरतः कोऽपि आगच्छति इति चिन्तयतु। एकः सिंहः आगच्छति, एकः पराक्रमी जनः आगच्छति, सिंहः आगच्छति इति वदामः चेत् तत्र रूपकं न भवति। कारणं किम्? तत्र उपमेयं तु नोक्तमेव, उक्तमेव नास्ति। तत्र रूपकं न भवति। रूपके उपमेयस्य अपि उपमानस्य अपि ऐडेंटिटी स्पष्टं भवति इति अवगन्तव्यम्। अत्र अयम् इति पदं राज्ञः कृते, उपमेयस्य कृते, धूर्झटिः इति उपमानः, द्वयोः अपि ऐडेंटिटी बहु क्लियर् भवति रूपके। किन्तु एषः एव सः इति अर्थः बोध्यते अत्र। सः तत्र रूपकालङ्कारः। इतोपि एक उदाहरणम् अत्र अस्ति। साध्वीयम् अपरा लक्ष्मीः असुधासागरोदिता इति अस्ति। इयं साध्वी एव अपरा लक्ष्मी, इयम् एषा अस्ति किल, एषा साध्वी महिला अपरा लक्ष्मीः एव अस्ति, या सुधासागरात् न उत्पन्ना इति अर्थः। अत्र इयं शब्दः उपमेयम्, इयं साध्वी उपमेयं, लक्ष्मीः इति उपमानम्। अत्र रूपकम्। एषा एव लक्ष्मीः इति उच्यते इति कारणेन रूपकम्। एषा लक्ष्मीः इव इति भवति चेत् उपमा। अत्र एषा एव लक्ष्मीः इति कारणेन रूपकम्। इदानीं वयं प्रकृतकाव्ये पश्यामः, यादवाभ्युदय महाकाव्ये कांश्चन सन्दर्भान् पश्यामः। द्वितीयश्लोकः अस्ति, यदेकैकगुणप्रान्ते श्रान्ता निगमवन्दिनः यथावद्वर्णने तस्य किमुतान्येमितं पचाः इति। अत्र कदाचित् केषुचित् श्लोकेषु द्वित्र अलङ्काराः अपि भवन्ति, सङ्करः इति उच्यते। किन्तु अत्र कुत्र रूपकम् इत्येव अस्माभिः द्रष्टव्यम् एतेषु श्लोकेषु। इदानीं पश्यतु, निगमवन्दिनः, निगमाः एव वन्दिनः, निगमवन्दिनः, अभेद आरोपात् रूपकम्। निगमाः उपमेयं, वन्दिनः उपमानम्। वेदाः इव वन्दिनः इव, ये गायकाः भटाः इव गायन्ति इव अस्ति इति, तर्हि निगमाः एव वन्दिनः इति अभेद आरोपात् रूपकं भवति। एवम् अन्य श्लोकाः अत्र उक्ताः। एतेषु श्लोकेषु कुत्र कुत्र रूपकम् इति वयं किञ्चित् विचारं कृत्वा आगच्छामः। अग्रिमवर्गे वयं चर्चां कुर्मः। यदा अहम् एकवारं श्लोकान् पठामि। यदपत्यसमुद्भूतः
पुण्यकीर्तिः पुरूरवाः सताम् आहितवन् हीनां विहारस्थेयतां ययौ यशः प्रसूनसुरभिः यदुसन्तानपादपः बभूव विबुधः प्रीत्यै बहुशाखः क्षमातले अधर्मनिघ्नैरधुना धर्मसेतुविभेदैः असङ्ख्यैरद्भुतैस्तुङ्गैः क्रम्ये राक्षसपर्वतैः अमितस्य महिम्नस्ते प्रयातुं पारमिच्छतां वितथा वेदपान्थानां यत्र सायं गृहा गतिः। एते पञ्चशाः श्लोकाः सन्ति। एतेषु वयं कुत्र रूपकम् इत्येव किञ्चित् विचारं कुर्मः अग्रिमबुधवासरे। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीपते वेङ्कटेशाय वेदान्तगुरवे नमः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः भगिनी। धन्यवादः भगिनी। नमस्कारः। धन्यवादः।